Question 14. Shri Arvindashramasya Vidyalaye Chhatraः Pratidinam Kada Kada Khadanti. A. Te Taah Cha Pratidinam Pratah Ashtavadane Madhyahne Dwadashavadane Ratrikale अष्टवादने च खादन्ति. B. ते ताः छात्राः च प्रतिदिनं प्रातःकाले सपादसप्तवादने खादन्ति. मध्याह्ने 12वादने खादन्ति. रात्रिकाले 9वादने खादन्ति. C. ते ताः छात्राः च प्रतिदिनं प्रातः सपादसप्तवादने मध्याह्ने 11:30 रात्रिकाले 9वादने च खादन्ति. D. ते ताः छात्राः च प्रतिदिनं प्रातः सपादसप्तवादने अल्पाहारं खादन्ति. मध्याह्ने 11:30 भोजनं कुर्वन्ति. सायं 7:30 रात्रिभोजनं खादन्ति.